श्रीसूर्यनामवर्णनस्तोत्रं भविष्य पुराणे ब्रह्मोवाच नामभिक्संस्तुतो देवो व्यैरर्कत्परितुष्यति तानि ते कीर्तयाम्येष यथावदनो पूर्वतः न मत्सूर्याय नित्याय रवये कार्यबानवे भास्कराय मतङ्गाय मार्तण्डाय विवस्वते आदित्या आदिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दिधिसम्भव नमो गोपतये नित्यं दिशां च पतये नमः नमो धात्रे विधात्रे च अर्यम्णे वरुणाय च भूष्णे भगाय मित्राय भर्जन्यायां च वै नमः नमो हितकृते नित्यं धर्माय तपनाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणि नित्यं त्र्यम्बकाय तथात्मने नमस्ते सप्त लोके नमस्ते सप्त सप्तये एकस्मै नमस्तुभ्यमेकचक्ररताय च ज्योतिषां पतये नित्यं सर्वप्रणावृते नमः हिताय सर्वभूतानां शिवायार्तिहराय च नमः पद्मप्रबोधाय नमो द्वादशमूर्तये कविजाय नमस्तुभ्यं नमस्तारासुताय च भीमजाय नमस्तुभ्यं पावकाय च वै नमः दिशनाय नमो नित्यं नमः कृष्णाय नित्यदा पुत्राय नमो, नमो लक्ष्याय नित्य एतान्यादित्यनामानि मया प्रोक्तानि वै आरा पुरा आराधनाय देवस्य सर्वकामेन सुव्रत सायं प्रातः शुशिर्भूत्वा यक् पठेत् सुसमाहितः स कामान् यताहं प्राप्तवान् पुरा प्रसाद भास्कर महात्मन श्री काम क्रिियाती धर्म धर्मुया आथुरो मुच्य से रोगा बद्ध मुच्य से बंदना राज्यार्ती राज्यनोती काम काम एतज्जव्यं रहस्यं च छन्द्योपासनमेव च एतेन जपमात्रेण नरपापात् प्रमुच्यते इति श्रीभविष्यमहापुराणे ब्राह्मे पर्वणि सप्तमी कल्पे भ्रग्मत् प्रोक्तसूर्यनामवर्णनं नामैकसप्ततिधमोऽध्यायः